ततो विमानादज विष्णुरुद्राः त्वद्गोपुराध्वर्यवरुह्य नः सद्यः स्त्रीः कृता देवि तवेच्छयैव सविस्मयास्त्वन्निकटं समीयुः। कृतप्रणामास्तव पादयुग्मनखेषु विश्वं प्रतिबिम्बितं ते विलोक्य चाचार्यममोघवाग्भिः पृथक् पृथक् तुष्टुरम्बिके त्वां नुतिप्रसन्ना निजसर्गशक्तिं महासरस्वत्यभिधामजाया रक्ष्याद्दशक्तिं हरये महालक्ष्म्याञ्जलीला निरते ददाता गौरीं महाकाल्याभिधां च दत्त्वा संहारशक्तिं गिरिशाय मातः नवाक्षरं मन्त्रमुदीरयन्ती बद्धाञ्जलिं स्तान् स्मितपूर्वमात्था ब्रह्मन् हरे रुद्रमदीयशक्ति त्रयेन दत्तेन सुखं भवन्तः ब्रह्माण्डसर्गस्थितिसंहृतिश्च कुर्वन्तु मे शासनया विनीताः मान्या भवद्भिः खलु शक्तयो मो स्यात् शक्तिहीनं सकलं विनिन्द्यं स्मरेत मां सन्ततमेव मुक्त्वा प्रस्थापयामासि ततां स्त्रीमूर्तिन् नत्वा त्रयस्ते भवतीं निवृत्ताः पुंस्त्वां गता आरुरुहुर्विमानम् सद्यस्थिरोदाः सुधा समुद्रः द्वीपो विमानचतिरो बभूवुः एकान्नवे पङ्कजसन्निधौ च हतासुरे ते खलु तस्तिवांसः दृष्टं नु सत्यं किमु बुद्धिमोहः स्वप्नो नु किं वेति न च न व्यजानान् तत्र स्त्रयस्ते खलु सत्यलोकवैकुण्ठकैलासकृतादिवासाः ब्रह्माण्डसृष्ट्यादिषु दत्तचित्ताः त्वां सर्वसक्ताम् अभिजन्त देवी सुधा समुद्रं तरलोर्मिमालं स्थानं मणिद्वीपमनोपमन्ते मञ्चे निषण्णां भवतीं च चित्ते पश्यामि ते देवि नमः प्रसीद त्वमेवाघभावा धृता सत्यवादिन्या जाता जिता क्रोधनात् क्रोधनिष्ठा इरा पिङ्गला त्वं सुषुम्ना च नाडी नमस्ते जगत्तारिणी त्राहि दुर्गे सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणी नमोऽस्तु ते नारायणी नमोऽस्तु ते। जय आदिपराशक्ति की जय।